अश्वपूर्वां रथमद्यां हस्तिनाद प्रबोधिनी देवी पुरक्मये श्रीमादेवी जुषतां हिरण्यप्राकारामार्द्रान् स्वलन्ते तृप्तां समर्पयन्ते पद्मवर्णान्तामिहो बह्वये श्रियां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां मां वृणे दिव्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः फलानि तपसा दन्तु मायान्तरायाश्च भाग्याः लक्ष्मी देव सख्यकीर्तिष्ठमणिनाथः राजर्भूर्वोद्विराट्रेन्मिन्कीर्तिवृद्धिं ददातु मे सिद्धिदासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यः अभूतिमतवृद्धिं च सर्वान् निर्मद मे गृहात् नित्यपुष्टां करिष्यति ईश्वरीकुं सर्वभूतानां तामिहो भक्त्वये श्रिया सत्यमधीमहि सोनागं रूपमन्नस्य परिश्री श्रियतां यशः प्रजाभूतामयि सम्भव कर्तमा दिव्यासय मे कुले मातरं पद्ममालिनी स्नजन्तु स्निग्धानि चिक्ली तव समे गृहे देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनी हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रायः करणीयस्तिं पिङ्गलां पद्ममालिनीं हिरण्मयीं लक्ष्मीं जातवेदो महावः जातवेदो लक्ष्मीमनपगामिनीं हिरण्यं प्रबोधं गामोदास्योऽस्मान् देयं पुरुषाणः देव्यै च विद्महे विष्णुपत्न्यै च धीमहि